ओम गणानान्वा गणपति गंगावामहे प्रियानान्वा प्रियपति गंगावामहे धीरात्मा निधिपति गंगावामहे वजो महाभजानि गर्भधमा समयासि गर्भधमा गायत्री त्रिषु जगत्यानुषु पन्द्या सह बृहस्निहा कवत्सु जीविः सम्यन्त्वा द्विपदा चतुपदा त्रिपदा षड्पदा विछन्दा अन्वाले विदेरत्यो नरसेनाजत्याग्रतो दूरमुदैति देवन्तरु सुतयतदेवेति दूरं गमन् ज्योतिहान् ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यवसो मनीषिणो जये गृणवन्ति विदधे हुधीरा जलपूर्वं जगमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रजानामुदचेतो धृतिशर्यो किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेने दम्भो दम्भोवनं भविष्यत् परिगृहीतममृतेन सर्वं माजीनज्यतायते सप्तहोदा तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् वृक्षः सामजो भूमि तस्मिन् प्रतिष्ठिता रचना भाविवारा यस्मिन् चित्तगं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारति स्वानिव जन्मज्ञाने नियते सुकृवाजिनैवाहि प्रतिसञ्जलजिरञ्जविषन्दन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपादौ भूमिगं सर्वदस्तिष्ठदशाङ्गुलं पुरुषमेवेत्तकं सर्वं जलभूतं च भाव्याम् उदामृतवशेषानो जलन्नेनादियो हते भीतावानस्य महिमातो जायानस्य पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्य प्रदन्वे प्रपादोर्ध्वोदयतुरुगः पादोषेह भवद्पुनः ततो विवङ्कटाभसासनानसने अभिततो विराट जायत विराजो हरिपुरुषः सजातो यरिचदपश्चात् भूमिमथो पुरः तस्मात् सर्वभूतः सान्द्रतं रेखदाज्यं मापसुस्ता चक्रे पायव्यानारण्यां ग्राम्याशे तस्मात् सर्वभूतरे च सामानिजगिरे छन्दा कुक्षिजगिरे तस्मात् स्वाजायन्त जे चौभया दतः गावो हजगिरे तस्मात् जाता भजावयः तं जयं बर्हिति प्रोषन् पुरुषं जातमग्रतः तेन देवाय जन्त सात्यारिहय चले जन्पुरुषं व्यदतो कतिधाव्यगवयन् मुखं किमस्याधेत्यं बाहो किमोरो पादाौ चेते ब्राह्मणौ मुखमासीत्वा राजन्यः कृतः ऊरो तदस्य च द्विषा वज्राङ्कुशूद्रो अजायत चन्द्रमा मनसो जातशशो सूर्यो अजायत श्रोता त्वायुष प्राणश मुखादग्निरजायत नाभ्या आसीदन्तरिषगं शेषौधो समवर्तदा प्रियाम्भो कृति सहस्रोता तथवरोगानद्वयन्ना च पुरुषेण विघादेवाजयमदन्वतवसन्तो स्यासीदाजन्त्रीमैत्मा सरधविः सप्ताशासन् परिधक्रिः सकलमिदः कृता देवाजयन्नन्तन्मानान् अपदरन् पुरुषं दशो माजघ्रेण जिज्ञमय दन्तदेवास्तानि धर्माणि प्रथमान्यासन्नाथे अनागं महिमानः सचन्द्रभूरे सन्ति देवाः अर्यः संवृतः पृथिवी
तत्रूपमेति तन्त्रतस्य देवत्वमाचारमग्रे भेदाहमेदं मुरुगं महन्तमाद्यवर्णन धर्मशः परस्तादमेव विदित्वादिनचुमेति नान्यः पन्था विजते यनाय प्रजापतिशरतिर्वेदन्तर्जायमानो बहुधा विजायते तस्य जोनिं परिपश्यन्ते धीरा तस्मिन् हरतभुवनानि स्वाजो देवेभ्यः जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्नाथसैवं ब्राह्मणोऽभ्या तस्य देवा असन्वसे श्रीशते लक्ष्मीशमनं बहुधा त्रिपाश्रीनक्षत्राणि रूपमसिनो व्यातं माक्षण्डिकाणा भूमैकाणा सर्वलोकमैकाणा हरिः ओम् हरो हर कष्ट हरो हर दुख हरो दारिद्र हरो नमामि शंकर भजामि शंकर नमामि शंकर भजामि शंकर हर हर शंभो तव शरणं हर हर शंभो तव शरणं ओम आसहो शिशालो प्रगभो न भीमो घन घनः चोबणचरि गणी नाम संक्रन्दनो निमिषैकवीरः सतगुं सीना अजयदाकमिन्द्र संक्रन्दनेन निमिषेण जिष्णुनाच्युत्कारेण दुच्चबनेन जिष्णुना तदिन्द्रेण जयत तत्सुवत्वं ज्योतो नरैकुहस्तेन विष्णा सैकुहस्तेः सनिखङ्गे विर्वसी सगुं सृता सयुध इन्द्रो गणेन सगुं सृतजिसोमपाबाहु सजुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पति परिधीया रथेन रक्षोहामिन्द्रापवादमानः प्रभञ्जन् सेनाः प्रमिळो जुधा जयन्नस्माकमित्यवितारथानां मा बलविजयाय सवीरः प्रवीरः सस्मान्माजी सहमानवग्रह अविवीरो अविशतवासहोजा चैत्रमिन्द्ररथमातिष्ठ गोविद गोत्रविदं गोविदं वज्रबाहुं जयन्तमज्प्रमिणन्द भोजसा हिमगुंशजाता अनुवीरयध्वमिन्द्रगुं शखाय अनसगुं रवध्वम् अविगोत्राणि सहसा गामानोतयो वीरः शतमन्युरिन्द्रः दुशवनः प्रजनाखाडयुध्योऽस्माकगुं सेना अवतु प्रियसो इन्द्रासान्नेता बृहस्पति दक्षिणा जयः पुरवेतु सोमः देवसेनानाम् अभिभञ्जति नाजयन्ति मरुतोच्छन्त्वग्रह्म इन्द्रस्य वृषौ वरुणस्य राज्ञा आद्यानां मरुता घोषतौ ग्रह्म मनसां भुवनचवानां गोघो देवानां जयता मुदस्तात् उत्तरिखय भगवन्नायुधान्युसुपनां मामकानां मनागुषि उदरहन् वाजिनान्युदधानां जयता जन्तु गोका अस्माकमिन्द्रः समृद्धि कुत्वसि अस्माकं च इखवसा जयन्तो अस्माकं वीरा उत्तरे भवन्तु अस्मानुदेवा अवता हवेको अमेघाजितं प्रतिलोभयन्ति ग्रहाणां गान्यपुये परेः अविप्रेहिर्दः सुशोकैरन्धेनामित्राश्रमसर्षचन्ताम् अवसृता परपदसर्वे ब्रह्मसगुंशते गच्छामि कञ्चनोच्छिकः पीता जयता नर इन्द्रो वः सर्वजचतो उग्रावः सन्तु भावो नाद्र्यारदासखा असोजासेना मरुतः परीखा मुखेति नभोरसा स्पर्धमाना ताङ्गो हततमसा पमृतेन जधामि अन्यो अन्यन्न जानन्न जरमाणाः सम्पदन्ति कुमारा शिखा इव अन्न इन्द्रो बृहस्पतिः शर्म यजतु विश्वाः शर्म यजतु कर्माणि ते कर्मणा छादय अभिसोमस्वा राजा मृते नानुवस्ताम पुरोपरि यो वर्णस्ते प्रणो